गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। श्री गुरुभ्यो नमः। हरि ओम। जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः पर्ष्यदति दुर्गाणि विश्वा नावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्य अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओष्ठ पृथ्वे बहुलान उर्वे भवातोकाय तनयाय शय्यो विश्वानि नो दुर्गः जातवेदस्सिन्धुं ननावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यवितातनूनाम् ओतानाजितगुं सहमानमुग्रमग्निगुं हुवेम परमा सदस्तात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवोऽतिदुरितात्यग्निः प्रत्नोषिकमेध्योद्वरेषु सनाचो होतानुव्यस्सत्सि स्वाञ्चाग्ने तनुवं विप्रयस्मान् स्वभ्यं च सौभगमायुजस्व गोभिर्जुष्टमहिजो निषिक्तं तवेन्द्रविष्णोरणसञ्चरेम नाकस्य पृष्ठमभि संवसानो वैष्णवीं लोकह्यमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। हरि ओम।